हरिः ओम् प्रजापतिरश्वमेधमसृजत सोऽस्मात्सृष्टोपाक्रामत् तमष्टादशिभिरनुप्रायुन्त तमाप्नोत् तमात्वाष्टादशिभिरवारुन्ध यदष्टादशि न आलभ्यन्ते यज्ञमेव तैरात्वा यजमानो वरुन्धे संवत्सरस्य वा एषा प्रतिमा यदष्टादशिनः द्वादशमासाः पञ्चर्तवः संवत्सरोऽष्टादशः यदष्टादशि न आलभ्यन्ते संवत्सरमेव तैरात्वा यजमानो वरुन्धे अग्निष्टेऽन्यान् पशूनुपाकरोति इतरेषु यूपेष्वष्टादशिनो जामित्वाय नवनवालभ्यन्ते सवीर्यत्वाय यदारण्यैः सर्गस्थापयेत् व्यवस्येताम् पिता पुत्रौ व्यध्वानक्रामेयुः विदुरम् ग्रामयोर्ग्रामान्तौ स्याताम् ऋक्षीकाः पुरुषव्याघ्राः परिमोषिण व्यादिनेस्तस्करारण्येष्वाजायेरन् तदाहुः अपसवो वायेते यदारण्यैः सर्गस्थापयेत् क्षिप्रे यजमानमरण्यम् ऋतगम् हरेयुः अरण्यायतनाह्यारण्यापसव इति यत्पशून्नालभेत अनवरुद्धा अस्य पसवः स्युः यत्पर्यग्निकृतानुसृजेत् यज्ञवेशसङ्कुर्यात् यत्पशूनालभते तेनैव पशूनवरुन्धे यत्पर्यग्निकृतानुसृजत्ययज्ञवेशसाय अवरुद्धा अस्य पसवो भवन्ति न यज्ञवेशसम्भवति न यजमानमरण्यम् ऋतगम् हरन्ति ग्राम्यैः सर्गस्थापयति एते वै पसवः क्षेमो नाम संपिता पुत्राववस्यतः समध्वानक्रामन्ति समन्तिकम् ग्रामयोर्ग्रामान्तौ भवतः नक्षीकाः पुरुषव्याघ्राः परिमोषिण व्यादिनेस्तस्करारण्येष्वाजायन्ते प्रजापतिरकामयतो भो लोकाववरुन्धीयेति स एतानुभयान् पशूनपश्यत् ग्राम्यागश्चारण्यागश्च तानालभत तैर्वै स उभौ लोकाववारुन्ध ग्राम्यैरेव पशुभिरिमम् लोकमवारुन्ध आरण्यैरमम् यद्ग्राम्यान् पशूनालभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः अनवरुद्धो वा एतस्य संवत्सर इत्याहुः य इतैतश्चातुर्मास्यानि संवत्सरम् प्रयुन्त इति एतावान्वै संवत्सरः यश्चातुर्मास्यानि यदेते चातुर्मास्या पसव आलभ्यन्ते प्रत्यक्षमेव तैः संवत्सरम् यजमानो वरुन्धे विवायेष प्रजया पशुभिरिदध्यते यः संवत्सरम् प्रयुङ्क्ते संवत्सरः सुवर्गो लोकः सुवर्गम् तु लोकम् नापराध्नोति प्रजा वै पसव एकादशिनी यदेत ऐकादशिना पसव आलभ्यन्ते
साक्षादेव प्रजाम् पशून्यजमानो वरुन्धे प्रजापतिर्विराजमसृजत सा सृष्टा स्वमेधम् प्राविशत् ताम् दशुभिरनुप्रायुन्त तामाप्नोति तामात्वा दशिभिरवारुन्ध यद्दशिन आलभ्यन्ते विराजमेव तैरात्वा यजमानो वरुन्धे एकादश दशत आलभ्यन्ते एकादशाक्षरात्तृष्टुप् त्रैष्टुपा पशवः पशूनेवावरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपाः पशवः बहुरूपा भवन्ति तस्माद्बहुरूपाः पशवः समृद्ध्यै अस्मै वै लोकाय ग्राम्याः पशव आलभ्यन्ते अमुष्मा आरण्याः यद्ग्राम्यान् पशूनालभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः उभयान् पशूनालभते ग्राम्यागश्चारण्यागश्च उभयोर्लोकयोरवरुद्ध्यै उभयान् पशूनालभते ग्राम्यागश्चारण्यागश्च उभयस्यान्नाद्यस्यावरुद्ध्यै उभयान् पशूनालभते ग्राम्यागश्चारण्यागश्च उभयेषाम् पशूनामवरुद्ध्यै त्रयस्त्रयो भवन्ति त्रय इमे लोकाः येषान् लोकानामाप्त्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् अस्मिन् लोके बहवः कामा इति यत्समानीभ्यो देवताभ्योऽन्ये पशव आलभ्यन्ते अस्मिन्नेव तम् लोके कामान् ददाति तस्मादस्मिन् लोके बहवः कामाः त्रयाणागुम् सह वपाजुहोति त्र्यावृतो वै देवाः त्र्यावृत इमे लोकाः येषान् लोकानामाप्त्यै येषान् लोकानाम् क्लृप्त्यै पर्यग्निकृतानारण्यानुत्सृजन्त्य हि गुंसायै युञ्जन्ति भ्रत्नमित्याह असौ वा आदित्यो भ्रत्नः आदित्यमेवास्मै युनक्ति अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति चलन्तमित्याह वायुर्वै चलन् वायुमेवास्मै युनक्ति परितस्तुष इत्याह इमे वै लोकाः परितस्तुषः इमे नैवास्मै लोकान् युनक्ति रोचन्ते रोचनादिवीत्याह नक्षत्राणि वै रोचनादिवी नक्षत्राण्येवास्मै रोचयति युञ्जन्त्यस्य काम्येत्याह कामानेवास्मै युनक्ति हरिविपक्षसेत्याह इमे वै हरिविपक्षसा इमा एवास्मै युनक्ति श्रोणादृष्णो नृवाहसेत्याह अहोरात्रे वै नृवाहसा अहोरात्रे एवास्मै युनक्ति एता एवास्मै देवता युनक्ति सुवर्गस्य लोकस्य समष्ट्यै केतुम् कृण्वन्न केतव इति ध्वजम् प्रतिमुञ्जति यस एवैनगुम् राज्ञाम् गमयति
जीमूतस्यैव भवति प्रतीकमित्याह यथा यजुरेवैतत् एतपन्तानः सवितः पूर्व्यास इत्यध्वर्युर्यजमानम् वाजयत्यभिजित्यै परा वा एतस्य यज्ञयेति यस्य पशुरुपाकृतोऽन्यत्र वेद्यायेति एतग्स्तोतरेतेन पता पुनरस्वमावर्तयासि न इत्याह वायुर्वै स्तोता वायुमेवास्य परस्ताद्ददात्यावृत्यै यथा वै हविषो गृहीतस्य स्कन्दति एवम् वा एतदस्वस्य स्कन्दति यदस्योपाकृतस्य लोमानि क्षीयन्ते यद्बालेषु काचा नावयन्ति लोमान्येवास्य तत्सम्भरन्ति भूर्भुवस्सुवरिति प्राजापत्याभिरावयन्ति प्राजापत्यो वा अश्वः स्वयैवैनम् देवतया समर्थयति भूरिति महिषी भुव इति वा वाता सुवरिति परिवृत्ति येषाम् लोकानामभिजित्यै हिरण्ययाः काचा भवन्ति ज्योतिर्वै हिरण्यम् राष्ट्रमस्वमेधः ज्योतिश्चैवास्मै राष्ट्रम् च समीची ददाति सहस्रम् भवन्ति सहस्रसंमितः सुवर्गो लोकः सुवर्गस्य लोकस्याभिजित्यै अपवायेतस्मात्तेज इन्द्रियम् वसवः श्रीक्रामन्ति योऽस्वमेधेन यजते वसवः स्वाञ्जन्तु गायत्रेण छन्दसेति महिष्यभ्यनक्ति तेजो वा आज्यम् तेजो गायत्री तेजसैवास्मै तेजो वरुन्धे रुद्रास्वाञ्जन्तु त्रैष्टुपेन छन्दसेति भावाता तेजो वा आज्यम् इन्द्रियम् दृष्टुप् तेजसैवास्मा इन्द्रियमवरुन्धे आदित्यास्वाञ्जन्तु जागतेन छन्दसेति परिवृत्ति तेजो वा आज्यम् वसवो जगति तेजसैवास्मै पशूनवरुन्धे पत्नयोऽभ्यञ्जन्ति श्रिया वा एतद्रूपम् यत्पत्नयः श्रियमेवास्मिन् तद्धदति नास्मात्तेज इन्द्रियम् वसवः श्रीरपक्रामन्ति लाजीन् शाजीन् यशो मम इत्यतिरिक्तमन्नमस्वायोपाहरन्ति प्रजामेवान्नादीम् कुर्वते एतद्देवा अन्नमत्रैतदन्नमत्ति प्रजापत इत्याह प्रजायामेवान्नाद्यम् ददते यदि नावजिग्रेत् अग्निः पशुरासीदित्यवग्रावयेत् अवहैव जिग्रति आग्राने वाजीक्रमैरत्यक्रमेद्वाजीद्यौस्ते पृष्ठम् पृथिवी सतस्तमित्यस्वमनुमन्त्रयते येषाम् लोकानामभिजित्यै समिद्धो अञ्जन्कृतलम् मदीनामित्यस्वस्या प्रियो भवन्ति सरूपत्वाय तेजसा वा एष ब्रह्मवर्चसेन व्यध्यते योऽस्वमेधेन यजते होता च ब्रह्मोद्यम् वददः तेजसा चैवैनम् ब्रह्मवर्चसेन च समर्थयतः दक्षिणतो ब्रह्मा भवति दक्षिणत आयतनो वै ब्रह्मा बार्हस्पत्यो वै ब्रह्मा ब्रह्मवर्चसमेवास्य दक्षिणतो ददाति तस्माद्दक्षिणोऽर्धो ब्रह्मवर्चसितलः
उत्तरतो होता भवति उत्तरत आयतनो वै होता आग्नेयो वै होता तेजो वा अग्निः तेज एवास्योत्तरतो ददाति तस्मादुत्तरोऽर्धस्तेजस्वितरः यूपमभितो भवतः यजमानदेवत्यो वै यूपः यजमानमेव तेजसा च ब्रह्मवर्चसेन च समर्थयतः किग्गिस्विदासीत् पूर्वचित्तिरित्याह द्यौर्वै वृष्टिः पूर्वचित्तिः दिवमेव वृष्टिमवरुन्धे किग्गिस्विदासीत् बृहद्वय इत्याह अश्वो वै बृहद्वयः अश्वमेवावरुन्धे किग्गिस्विदासीत् पिसङ्गिलेत्याह रात्रिर्वै पिसङ्गिला रात्रिमेवावरुन्धे किग्गिस्विदासीत् पिलिप्पिलेत्याह शीर्वै पिलिप्पिला अन्नाद्यमेवावरुन्धे कस्विदेकाकी चरतीत्याह असौ वा आदित्य एकाकी चरति तेज एवावरुन्धे कौत्सिज्जायते पुनरित्याह चन्द्रमा वै जायते पुनः आयुरेवावरुन्धे किग्गिस्सिद्धिमस्य भेषजमित्याह अग्निर्वै हिमस्य भेषजम् ब्रह्मवर्चसमेवावरुन्धे किग्गिस्विदावपनम् महदित्याह अयम् वै लोक आवपनम् महत् अस्मिन्नेव लोके प्रतितिष्ठति पृच्छामि त्वा परमन्तम् पृथिव्या इत्याह वेदिर्वै परोऽन्तः पृथिव्याः वेदिमेवावरुन्धे पृच्छामि त्वा भुवनस्य नाभिमित्याह यज्ञो वै भुवनस्य नाभिः यज्ञमेवावरुन्धे पृच्छामि त्वा विष्णो अश्वस्य रेत इत्याह सोमो वै विष्णो अश्वस्य रेतः सोमपीतमेवावरुन्धे पृच्छामि वाचः परमम् व्योमेत्याह ब्रह्म वै वाचः परमम् व्योम ब्रह्मवर्चसमेवावरुन्धे अपवाये तस्मात् प्राणाक्रामन्ति यो स्वमेधेन यजते प्राणाय स्वाहा व्यानाय स्वाहेति संयप्यमान आहुतिर्जुहोति प्राणानेवास्मिन् ददाति नास्मात् प्राणा अपक्रामन्ति अवन्ति स्वावन्तु प्रियन्त्वा प्रियाणाम् वर्षिष्ठमाप्यानाम् निधीनाम् त्वा निधिपतिगम् अवामहे वसो ममेत्याह अपैवास्मै तध्नुवते अतो द्युवन्त्येवैनम् अतोऽन्येवास्मै क्नुवते त्रिः पर्यन्ति त्रय इमे लोकाः येभ्य एवैनम् लोकेभ्यो दुवते त्रिः पुनः पर्यन्ति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनम् धुवते अपवायेतेभ्यः प्राणाक्रामन्ति ये यज्ञे पूर्णम् तन्मते नभकृत्वः पर्यन्ति नभ वै पुरुषे प्राणाः प्राणानेवात्मन् ददते नैभ्यः प्राणा अपक्रामन्ति अम्बे अम्बाल्यम्बिक इति पत्नीमुदानयति अह्वतैवैनाम् सुभगेकाम् पीलवासिनीत्याह तप एवैनामुपनयति सुवर्गे लोके सम्प्रोन्वाधामित्याह सुवर्गमेवैनाम् लोकम् गमयति
आहमजानि गर्भदमात्मजासि गर्भदमित्याह प्रजा वै पशवो गर्भः प्रजामेव पशूनात्मन् दत्ते देवा वा अश्वमेधे पवमाने सुवर्गम् लोकम् न प्राजानन् तमस्वप्राजानात् यत्सूचीभिरसि पदाम् कल्पयन्ति सुवर्गस्य लोकस्य प्रज्ञात्यै गायत्री तृष्टुजगतीत्याह यथा यजुरेवैतत् त्रय्यः सूच्यो भवन्ति अयस्मै यो रजता हरिण्यः अस्य वै लोकस्य रूपमयस्मै यः अन्तरिक्षस्य रजताः दिवो हरिण्यः दिशो वा अयस्मै यः अवान्तरदिशा रजताः ऊर्ध्वा हरिण्यः दिश एवास्मै कल्पयति कस्त्वाश्चति कस्त्वाभिशास्तीत्याहि गुंसायै अपवायेतस्माच्चीराष्ट्रम् क्रामति यो स्वमेधेन यजते ऊर्ध्वामेनामुच्रयदादित्याः श्रीर्वैराष्ट्रमश्वमेधः श्रियमेवास्मै राष्ट्रमूर्ध्वमुच्रयति वेणुभारङ्गिरा विवेत्याह राष्ट्रम् वै भारः राष्ट्रमेवास्मै पर्यूहति अतास्यामध्यमे ददामित्याह श्रीर्वै राष्ट्रस्य मध्यम् यमेवावरुन्धे शीते वाते पुनन्निवेत्याह क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे यद्धरिणीयवमत्तीत्याह विड्वैहरिणी राष्ट्रम् यवः विसञ्चैवास्मै राष्ट्रम् च समीची ददाति न पुष्टम् पशुमन्यत इत्याह तस्माद्राजा पशून्न पुष्यति शूद्राय दर्यजारा न पोषायतनायतीत्याह तस्माद्वैशी पुत्रम् नाभिषिञ्चते ययकाशकुन्तिकेत्याह विड्वैशकुन्तिका राष्ट्रमश्वमेधः विसञ्चैवास्मै राष्ट्रम् च समीची ददाति आहलमिति सत्पतीत्याह तस्माद्राष्ट्राय विशः सर्पन्ति आहतम् गवेपस इत्याह विड्वैगवः राष्ट्रम् पसः राष्ट्रमेव विस्याहन्ति तस्माद्राष्ट्रम् विसङ्गातुकम् माता च ते पिता च त इत्याह इयम् वै माता असौ पिता आभ्यामेवैनम् परिददाति अग्रम् वृक्षस्य रोहत इत्याह श्रीर्वै वृक्षस्याग्रम् श्रियमेवावरुन्धे प्रसुलामीदिते पिता गवे मुष्टिमदगुंसयदित्याह विड्वैगवः राष्ट्रम् मुष्टिः राष्ट्रमेव विस्याहन्ति तस्माद्राष्ट्रम् विसङ्गातुकम् अपवायेतेभ्यः प्राणाक्रामन्ति ये यज्ञे पूतम् वदन्ति ददिग्राविण्णो अकारिषमिति सुरभिमतिमृचम् वदन्ति प्राणा वै सुरभयः प्राणानेवात्मन् ददते नैभ्यः प्राणा अपक्रामन्ति आपो हिष्टामयो भुव इत्यद्भिर्मार्जयन्ते आपो वै सर्वा देवताः देवताभिरेवात्मानम् पवयन्ते प्रजापतिप्रजा सृष्ट्वा प्रेणानुप्राविशत् ताभ्यः पुनः सम्भवितुम् नाशक्नोत् सोऽब्रवीत् रुद्रवदित्सः यो मेधः पुनः संवददिति तम् देवा अश्वमेधेनैव समफलन्
ततो वैत आद्रुवन् योऽस्वमेधेन यजते प्रजापतिमेव सम्बलत्युत्नोति पुरुषमालभते वैराजो वै पुरुषः विराजमेवालभते अतो अन्नम् वै विराट् अन्नमेवावरुन्धे अश्वमालभते प्राजापत्यो वा अश्वः प्रजापतिमेवालभते अतो श्रीर्वा एकसपम् श्रियमेवावरुन्धे गामालभते यज्ञो वै गौः यज्ञमेवालभते अथो अन्नम् वै गौः अन्नमेवावरुन्धे अजावी आलभते भूम्ने अतो पुष्टिर्वै भूमा पुष्टिमेवावरुन्धे पर्यग्निकृतम् पुरुषम् चारण्यागस्तोत्सृतम् जहिगुंसायै उभौ वा एतौ पशु आलभ्येते यश्चावमो यश्च परमः तेऽस्योभये यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिभूता भवन्ति नैनम् दंश्नवः पशवो यज्ञे बद्धाः अभीष्टा अभिप्रीताः अभिजिता अभिहुता हि गुंसन्ति योऽस्वमेधेन यजते यवुचैनमेवम् वेद प्रथमेन वा एष स्तोमेन रात्वा चतुष्टोमेन कृतेनायानामुत्तरे हन्ने एकविगुंसे प्रतिष्ठायाम् प्रतितिष्ठति एकविगुंसात् प्रतिष्ठाया ऋतूनन्वारोहति ऋतवो वै पृष्ठानि ऋतवः संवत्सरः ऋतुष्वेव संवत्सरे प्रतिष्ठाया देवता अभ्यारोहति सक्वरय पृष्ठम् भवन्त्यन्यदन्यच्छन्दः अन्ये वा एते पशव आलभ्यन्ते उदेव ग्राम्याः उदेवारण्याः अहरेव रूपेण समर्थयति अतो अन्न एवैष बलिक्रियते तदाहुः अपशवो वा एते यदजावयश्चारण्याश्च एते वै सर्वे पशवः यद्गव्या इति गव्यान् पशूनुत्तमे हन्नालभते तेनैवोभयान् पशूनवरुन्धे प्राजापत्या भवन्ति अनभिजितस्याभिजित्यै सौरीर्नवश्वेतावसा अनुबन्ध्या भवन्ति अन्तत एव ब्रह्मवर्चसमवरुन्धे सोमाय स्वराज्ञेनो वाहावनड्वाहाविति द्वन्द्विनः पशूनालभते अहोरात्राणामभिजित्यै पशुभिर्वा एष वृध्यते योऽस्वमेधेन यजते सकलम् कल्माषम् किकितीवम् विदीकयमिति त्वाष्टान् पशूनालभते पशुभिरेवात्मानगम् समर्थयति ऋतुभिर्वा एष वृध्यते योऽस्वमेधेन यजते विसङ्गास्त्रयो वा सन्ता इत्युतु पशूनालभते ऋतुभिरेवात्मानगुम् समर्थयति आवा एष पशुभ्यो वृच्यते योऽस्वमेधेन यजते पर्यग्निकृता उत्सृजन्त्यनाम् प्रस्काय प्रजापतिरकामयत महानन्नादस्यामिति स एतावस्वमेधे महिमानावपश्यत् तावगृह्णीत ततो वैद महानन्नादो भवत् यः कामयेत महानन्नादस्यामिति स एतावस्वमेधे महिमानौ गृह्णीत महानेवान्नादो भवति यजमानदेवत्या वै वपा राजा महिमा यद्वपाम् महिम्नो भयतः पर्यजति यजमानमेव राज्येन भयतः परिगृह्णाति पुरस्तात् स्वाहाकारा वा अन्ये देवाः
उपरिष्टात् स्वाहाकारा अन्ये देवा एते स्व एव मेभ्य उपयेव रुध्यन्ते यद्वपाम् महिम्नो भयदः पर्यजति तानेवोभयान् प्रीणाति वैश्वदेवो वा स्वः तय्यत्प्राजापत्यम् कुर्यात् या देवता अपि भागाः ता भागधेयेन व्यर्थयेत् देवताभ्यः समदम् दद्यात् स्तेगान्दगृष्ट्राभ्याम् मण्डूकाञ्जम्बेभिरिति आज्यमवदानम् कृत्वा प्रतिसंज्ञायमाहुतिर्जुहोति या एव देवता अपि भागाः ता भागधेयेन समर्थयति न देवताभ्यः समदम् ददाति चतुर्दशैताननुभागाञ्जुहोत्यनन्तरित्यै प्रयासाय स्वाहेति 15 वा अर्धमासस्य रात्रयः अर्धमासः संवत्सरः आप्यते देवासुराः संयत्ता आसन् ते ब्रुवन्नग्नयः सृष्टकृतः अश्वस्य मेध्यस्य वयमुद्धारमुद्धरामहै अदैतानभिपभामेति ते लोहितमुदहरन्त ततो देवा अभवन् परासुराः यत्सृष्टकृत्यो लोहितम् जुहोति भ्रातृव्याभिभूत्यै भवत्यात्मना परास्य भ्रातृव्यो भवति गोमृगकण्ठेन प्रथमामाहुतिम् जुहोति पशवो वै गोमृगः रुद्रोऽग्निः सृष्टकृत् रुद्रादेव पशूनन्तर्ददाति अतो यत्रैषाहुतिर्हूयते न तत्र रुद्रः पशूनपि मन्यते अश्वशपेन द्वितीयामाहुतिम् जुहोति पशवो वा एकशपम् रुद्रोऽग्निः सृष्टकृत् रुद्रादेव पशूनन्तर्ददाति अथो यत्रैषाहुतिर्हूयते न तत्र रुद्रः पशूनपि मन्यते अयस्मयेनकमण्डलुना तृतीया आहुतिम् जुहोत्यायास्यो वै प्रजाः रुद्रोऽग्निः सृष्टकृत् रुद्रादेव प्रजा अन्तर्ददाति अतो यत्रैषाहुतिर्हूयते न तत्र रुद्रप्रजा अभिमन्यते अश्वस्य वा आलब्धस्य मेधमुदक्रामत् तदश्वस्तोमीयमभवत् यदश्वस्तोमीयम् जुहोति समेधमेवैनमालभते आज्येन जुहोति मेधो वा आज्यम् मेधोऽश्वस्तोमीयम् मेधेनैवास्मिन्मेधम् ददाति षट्रिकम् सदम् जुहोति षट्रिकम् सदक्षरा बृहती बार्हदा पशवः सा पशूनाम् मात्रा पशूनेव मात्रया समर्थयति ता यद्भूयसीर्वा कनीयसीर्वा जुहुयात् पशून्मात्रया व्यर्थयेत् षट्रिकम् सदम् जुहोति षट्रिकम् सदक्षरा बृहती बार्हदा पशवः सा पशूनाम् मात्रा पशूनेव मात्रया समर्थयति अश्वस्तोमीयगम् हुत्वा द्विपदा जुहोति द्विपाद्वै पुरुषो द्विप्रतिष्ठः तदेनम् प्रतिष्ठया समर्थयति तदाहुः अश्वस्तोमीयम् पूर्वगम् होतव्या द्विपदा इति अश्वो वा अश्वस्तोमीयम् पुरुषो द्विपदाः अश्वस्तोमीयगम् भूत्वा द्विपदा जुहोति तस्माद्द्विपाच्चतुष्पादमत्ति अतो द्विपद्येव चतुष्पदः प्रतिष्ठापयति द्विपदा हुत्वा नान्यामुत्तरामाहुतिम् जुहुयात्
यदन्यामुत्तरामाहुतिम् जुहुयात् प्रप्रतिष्ठायाश्च वेद द्विपदा अन्ततो जुहोति प्रतिष्ठित्यै प्रजापतिरश्वमेधमसृजत सोऽस्मात् सृष्टोपाक्रामत् तञ्यज्ञक्रतुभिरन्वैश्चत् तञ्यज्ञक्रतुभिर्नान्वविन्दत् तमिष्टिभिरन्वैश्चत् तमिष्टिभिरन्वविन्दत् तदिष्टीनामिष्टित्वम् यः संवत्सरमिष्टिभिर्यजते अश्वमेव तदन्विष्यति सावित्र्यो भवन्ति इयम् वै सविता यो वा अस्यान्नस्य धियो निलयते अस्याम् वावतम् विन्दन्ति न वा इमाम् कश्चनेत्याहुः तिर्यङ्नोर्ध्वोऽद्येतुमर्हतीति यत्सावित्र्यो भवन्ति सवितृप्रसूतये वैनमिच्छति ईश्वरो वा स्वप्रमुक्तः पराम् परावतम् गन्तोः यत्सायन्तृतीर्जुहोति अश्वस्य यत्यै धृत्यै यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्छति यत्सायन्तृतीर्जुहोति अश्वस्यैव यत्यै धृत्यै तस्मात् सायम् प्रजाः क्षेम्या भवन्ति यत्प्रातरिष्टिभिर्यजते अश्वमेव तदन्विच्छति तस्माद्दिवा नष्टैषयेति यत्प्रातरिष्टिभिर्यजते सायन्तृतीर्जुहोति अहोरात्राभ्यामेवैनमन्विच्छति अतो अहोरात्राभ्यामेवास्मै योगक्षेमम् कल्पयति अपवाये तस्मात् श्रीराष्ट्रम् ग्रामति योऽश्वमेधेन यजते ब्राह्मणौ वीणागातिनौ गायतः श्रिया वा एतद्रूपम् यद्वीणा श्रियमेवास्मिन् तद्धत्तः यथा खलु वै पुरुषः श्रियमश्नुते वीणास्मै वाद्यते तदाहुः यदुभौ ब्राह्मणौ गायेताम् प्रप्रगंसुगास्मा श्रीः स्यात् न वै ब्राह्मणे श्रीरमत इति ब्राह्मणोऽन्यो गायेत् राजन्योऽन्यः ब्रह्म वै ब्राह्मणः क्षत्रगम् राजन्यः तथाहास्य ब्रह्मणा च क्षत्रेण चोभयतः श्रीः परिगृहीता भवति तदाहुः यदुभौ दिवा गायेताम् अपास्मात् राष्ट्रम् ग्रामेत् न वै ब्राह्मणे राष्ट्रगम् रमत इति यदा खलु वै राजा कामयते अथ ब्राह्मणम् जिनाति दिवा ब्राह्मणो गायेत् नक्तगम् राजन्यः ब्रह्मणो वै रूपमहः क्षत्रस्य रात्रिः तदाहास्य ब्रह्मणा च क्षत्रेण चोभयतो राष्ट्रम् परिगृहीतम् भवति इत्ययजदा इत्यपज इति ब्राह्मणो गायेत् इष्टापूर्तम् वै ब्राह्मणस्य इष्टापूर्ते नैवैनगुम् स समर्थयति इत्यजिना इत्ययुध्यता इत्यमुकुम् सङ्ग्राममहन्निति राजन्यः युद्धम् वै राजन्यस्य युद्धे नैवैनगुम् स समर्थयति अकृप्ता वा एतस्य तव इत्याहुः योऽश्वमेधेन यजत इति तिस्रोऽन्यो गायति तिस्रोऽन्यः षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेवास्मै कल्पयतः ताभ्यागुम् सग्रस्तायाम् अनोयुक्ते च सते च ददाति सदायुः पुरुषः सतेन्द्रियः
आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वेषु वा येषु लोकेषु मृत्यवोन्मायत्ताः तेभ्यो यदाहुतिर्न जुहुयात् लोके लोकयेनं मृत्युर्विन्देत् मृत्यवे स्वाहा मृत्यवे स्वाहेत्यपि पूर्वमाहुतिर्जुहोति लोकादेव मृत्युमवयजते नैनं लोके लोके मृत्युर्विन्दति यदमुष्मै स्वाहामुष्मै स्वाहेति जुह्वन्त्वम् चक्षीद बहुम् मृत्युममृत्युम् कुर्वीद मृत्यवे स्वाहेत्येकस्मायेवैकाञ्जुहुयात् एको वा अमुष्मिन्लोके मृत्युः असनया मृत्युरेव तमेवामुष्मिन्लोके वयजते भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिम् जुहोति भ्रूणहत्यामेवावयजते तदाहुः यद्भ्रूणहत्यापात्र्यात कस्माद्यज्ञेऽपि क्रियत इति अमृत्युर्वा अन्यो भ्रूणहत्याया इत्याहुः भ्रूणहत्या वावमृत्युरिति यद्भ्रूणहत्यायै स्वाहेत्यवभृत आहुतिम् जुहोति मृत्युमेवाहुत्या तर्पयित्वा परिपाणम् कृत्वा भ्रूणग्ने भेषजम् करोति एतागुम् हवै मुण्डिप औदन्यवः भ्रूणहत्यायै प्रायश्चित्तिम् विदाञ्चकार यो हास्यापि प्रजायाम् ब्राह्मणगम् मन्ति सर्वस्मै तस्मै भेषजम् करोति जुम्बकाय स्वाहेत्यवभृतवुन्तमाहुतिम् जुहोति वरुणो वै जुम्बकः अन्तत एव वरुणमवयजते खलतेर्विक्लितस्य शुक्लस्य पिङ्गाक्षस्य मूर्धम् जुहोति एतद्वै वरुणस्य रूपम् रूपेणैव वरुणमवयजते वारुणो वा स्वः तम् देवतया व्यर्थयति यत्प्राजापत्यम् करोति नमो राज्ञे नमो वरुणायेत्याह वारुणो वा स्वः स्वयैवैनम् देवतया समर्थयति नमो स्वाय नमः प्रजापतय इत्याह प्राजापत्यो वा स्वः स्वयैवैनम् देवतया समर्थयति नमोऽधिपतय इत्याह धर्मो वा अधिपतिः धर्ममेवावरुन्धे अधिपतिरस्यधिपतिम् मा कुर्वधिपतिरहम् प्रजानाम् भूयासमित्याह अधिपतिमेवैनकम् समानानाम् करोति माम् देहि मयि देहीत्याह आशिषमेवैतामासास्ते उपाकृताय स्वाहेत्युपाकृते जुहोति आलब्धाय स्वाहेति नियुक्ते जुहोति हुताय स्वाहेति हुते जुहोति येषाम् लोकानामभिजित्यै प्रभा एष येभ्यो लोकेभ्यश्च वदे यो स्वमेधेन यजते आग्नेयमयीन्द्राग्रमास्विनम् तान् वसूना लभते प्रतिष्ठित्यै यदा आग्नेयो भवति अग्निः सर्वा देवताः देवता एवावरुन्धे ब्रह्म वा अग्निः क्षत्रमिन्द्रः यदैन्द्राग्नो भवति ब्रह्मक्षत्रे एवावरुन्धे यदा आश्विनो भवति आशिषामवरुध्यै त्रयो भवन्ति त्रय इमे लोकाः येष्वेव लोकेषु प्रतितिष्ठति अग्नयेकम् होमुचेष्टाकपाल इति दशहवशविष्टिर्निर्वपति दशाक्षरा विराट् अन्नम् विराट् विराजैवान्नाद्यमवरुन्धे
अग्नेर्मन्वे प्रथमस्य प्रचेतस इति याज्ञानुवाक्या भवन्ति सर्वत्वाय यद्यस्वमपदवद्विन्देत् आग्नेयमष्टाकपालम् निर्वपेत् सौम्यम् चरम् सावित्रमष्टाकपालम् यदा आग्नेयो भवति अग्निः सर्वा देवताः देवताभिरेवैनम् विषज्यति यत्सौम्यो भवति सोमो वावोषधीनागुम् राजा याभ्य एवैनम् विन्दति ताभिरेवैनम् विषज्यति यत्सावित्र्यो भवति सवितृप्रसूत एवैनम् विषज्यति एताभिरेवैनम् देवताभिर्विषज्यति अगतो हैव भवति पौष्णम् चरन् निर्वपेत् यदि श्रोणः स्यात् पूषा वै श्रौण्यस्य विषगे स एवैनम् विषज्यति अश्रोणो हैव भवति रौद्रम् चरन् निर्वपेत् यदि महती देवता विमन्येत एतद्देवत्यो वा अश्वः स्वयैवैनम् देवतया विषज्यति अगतो हैव भवति वैश्वानरम् द्वादशकपालम् निर्वपेन्मृगाघरे यदि नागच्छेत् इयम् वा अग्निर्वैश्वानरः इयमेवैनमर्चिभ्याम् परिरोधमानयति आहैव सुत्यमहर्गच्छति यद्यदीयात् अग्नयेगम् होमुचेष्टाकपालः सौर्यम् पयः वायव्य आज्यभागः यजमानो वा स्वः अगुम्मसा वा एष गृहीतः यस्यास्वो मेधाय प्रोक्षितोऽद्येति यदगुम् होमुचे निर्वपति अगुम्मस एव तेन मुच्यते यजमानो वा स्वः रेतसा वा एष वृध्यते यस्यास्वो मेधाय प्रोक्षितोऽध्येति सौर्यगम् रेतः यत्सौर्यम् पयो भवति रेतसैवैनगुम् समर्थयति यजमानो वा स्वः गर्भैर्वा एष वृध्यते यस्यास्वो मेधाय प्रोक्षितोऽध्येति वायव्या गर्भाः यद्वायव्य आज्यभागो भवति गर्भैरेवैनगुम् समर्थयति अथो यस्यैषाश्वमेधे प्रायश्चित्ति क्रियते इष्ट्वावसीयान् भवति तदाहुः द्वादश ब्रह्मौधनान् सर्गस्थिते निर्वपेत् द्वादशभिर्वेष्टिभिर्यजेयेति यदिष्टिभिर्यजेत उपनामुकयेनम् यज्ञः स्यात् पापीयागुस्तु स्यात् आप्तानि वा एतस्य छन्दागुंसि ययीजानः तानि वयेतानि पासु पुनः प्रयुञ्जेतेति सर्वा वै सर्गस्थिते यज्ञे वागाप्यते साप्ता भवति यातयाम्नि क्रूरीकृते वहि भवत्यनुष्कृता सा न पुनः प्रयुज्येत्याहुः द्वादशैव ब्रह्मौधनान् सर्गस्थिते निर्वपेत् प्रजापतिर्वा वोदनः यज्ञप्रजापतिः उपनामुकयेनम् यज्ञो भवति न पापीयान् भवति द्वादश भवन्ति द्वादशमासाः संवत्सरः संवत्सर एव प्रतितिष्ठति एष वै विभुर्नाम यज्ञः सर्वगम् ह वै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रभुर्नाम यज्ञः सर्वगम् ह वै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वा ऊर्जस्वान्नाम यज्ञः सर्वगम् ह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वगम् ह वै तत्र पयस्वद्भवति
यत्रैतेन यज्ञेन यजन्ते एष वै विधृतो नाम यज्ञः सर्वगम् ह वै तत्र विधृतम् भवति यत्रैतेन यज्ञेन यजन्ते एष वै व्यावृत्तो नाम यज्ञः सर्वगम् ह वै तत्र व्यावृत्तम् भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रतिष्ठितो नाम यज्ञः सर्वगम् ह वै तत्र प्रतिष्ठितम् भवति यत्रैतेन यज्ञेन यजन्ते एष वै तेजस्वी नाम यज्ञः सर्वगम् ह वै तत्र तेजस्वी भवति यत्रैतेन यज्ञेन यजन्ते एष वै ब्रह्मवर्चसी नाम यज्ञः आह वै तत्र ब्राह्मणो ब्रह्मवर्चसी जायते यत्रैतेन यज्ञेन यजन्ते एष वा अधिव्याधी नाम यज्ञः आह वै तत्र राजन्यो दिव्याधी जायते यत्रैतेन यज्ञेन यजन्ते एष वै दीर्घो नाम यज्ञः दीर्घायुषे ह वै तत्र मनुष्या भवन्ति यत्रैतेन यज्ञेन यजन्ते एष वै कृतो नाम यज्ञः कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते तार्प्येणास्वगम् संज्ञपयन्ति यज्ञो वै तार्प्यम् यज्ञेनैवैनकम् समर्थयन्ति यामेन साम्ना प्रस्तोतानुपतिष्ठते यमलोकमेवैनम् गमयति तार्प्ये च दुर्गति वासे चास्वगम् संज्ञपयन्ति एतद्वै पशूनागुम् रूपम् रूपेणैव पशूनवरुन्धे हिरण्यकशिपु भवति तेजसोऽवरुध्यै रुक्मो भवति सुवर्गस्य लोकस्यानुख्यात्यै अश्वो भवति प्रजापतेराप्यै अस्य वै लोकस्य रूपम् तार्प्यम् अन्तरिक्षस्य कृत्यदिवासः दिवगो हिरण्यकशिपो आदित्यस्य रुक्मः प्रजापतेरश्वः इममेव लोकम् तार्प्येणाप्नोति अन्तरिक्षम् कृत्यदिवासेन दिवगम् हिरण्यकशिपुना आदित्यगम् रुक्मेण अश्वेनैव मेध्येन प्रजापतेः सायुज्यगुम् स लोकदामाप्नोति एतासामेव देवतानागुम् सायुज्यम् साष्टिदागुम् समानलोकदामाप्नोति योऽश्वमेधेन यजते यवुजैनमेवम् वेद आदित्यास्याङ्गिरसश्च सुवर्गे लोके स्पर्धन्त तेऽङ्गिरस आदित्येभ्यः अमुमादित्यमस्वर्गस्वेदम् भूतम् दक्षिणामनयन् ते ब्रुवन् यन्नो नेष्ट सवर्यो भूदिति तस्मादस्वगम् सवर्येत्याह्वयन्ति तस्माद्यज्ञो वरोधीयते यत्प्रजापतिरालब्धोऽस्वो भवति तस्मादस्वो नाम यत्स्व यदरुरासीत् तस्मादर्वा नाम यत्सद्यो वाजान् समजयत् तस्माद्वाजी नाम यदसुराणाम् लोकानादत्त तस्मादादित्यो नाम अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम् यदश्वमेधेऽग्नौ चित्य उत्तरभेदिमुपभवति योनिमन्तमेवैनमायतनवन्तम् करोति योनिमानायतनवान् भवति य एवम् वेद प्राणापानौ वा एतौ देवानाम् यदर्काश्वमेधौ प्राणापानावेवावरुन्धे ओजो बलम् वै एतौ देवानाम् यदर्काश्वमेधौ ओजो बलमेवावरुन्धे अग्निर्वा अश्वमेधस्य योनिरायतनम् सूर्योऽग्नेर्योनिरायतनम्
यदश्वमेधेऽग्नौ चित्य उत्तरभेदिम् चिनोति तावर्काश्वमेधौ अर्काश्वमेधावेवावरुन्धे अथो अर्काश्वमेधयोरेव प्रतितिष्ठति प्रजापतिम् वै देवाः पितरम् पशुम् भूतम् मेधाया लभन्त तमालभ्योपावसन् प्रातर्यष्टाः स्मः इति एकम् वा एतद्देवानामहः यः संवत्सरः तस्मादश्वः पुरस्तात् संवत्सर आलभ्यते यत्प्रजापतिरालब्धोऽश्वो भवति तस्मादश्वः यत्सद्यो मेधो भवत् तस्मादश्वमेधः वेदुकोऽश्वमासुम् भवति य एवम् वेद यद्वै तत्प्रजापतिरालब्धोऽश्वो भवत् तस्मादश्वः प्रजापते पशूनामनुरूपतमः आस्य पुत्रप्रतिरूपो जायते य एवम् वेद सर्वाणि भूतानि संवृत्या लभते स एनम् देवास्तेजसे ब्रह्मवर्चसाय भरन्ति योऽश्वमेधेन यजते यवुचैनमेवम् वेद एतद्वै तद्देवा एताम् देवताम् पशुम् भूतम् मेधाया लभन्त यज्ञमेव यज्ञेन यज्ञमयजन्त देवाः कामप्रम् यज्ञमकुर्वत ते वृतत्वमकामयन्त ते वृतत्वमगच्छन् योऽश्वमेधेन यजते देवानामेवायनेनैति प्राजापत्येनैव यज्ञेन यजते कामप्रेण अपुनर्मारमेव गच्छति एतस्य वै रूपेण पुरस्तात् प्राजापत्यमृषभन्तु परम् बहुरूपमालभते सर्वेभ्यः कामेभ्यः सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वम् जयति योऽश्वमेधेन यजते यवुचैनमेवम् वेद यो वा अश्वस्य मेध्यस्य लोमनी वेद अश्वस्यैव मेध्यस्य लोमम् जुहोति अहोरात्रे वा अश्वस्य मेध्यस्य लोमनी यत्सायम् प्रातर्जुहोति अश्वस्यैव मेध्यस्य लोमम् जुहोति एतदनुहृदिः स्म वै पुरा अश्वस्य मेध्यस्य लोमम् जुह्वति यो वा अश्वस्य मेध्यस्य पदे वेद अश्वस्यैव मेध्यस्य पदे पदे जुहोति दर्शपूर्णमासौ वा अश्वस्य मेध्यस्य पदे यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेध्यस्य पदे पदे जुहोति एतदनुहृदिः स्म वै पुरा अश्वस्य मेध्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेध्यस्य विवर्तनम् वेद अश्वस्यैव मेध्यस्य विवर्तने जुहोति असौ वा आदित्योऽश्वः स आहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रम् जुहोति अश्वस्यैव मेध्यस्य विवर्तने जुहोति एतदनुहृदिः स्म वै पुरा अश्वस्य मेध्यस्य विवर्तने जिह्वति हरि ओम् अमदे शूद्रम् अमदे नस्करम् नारकाय वीरणम् पाप्मने
दृष्टाय शैलोषम् धर्माय सुभाषणम् धर्माय रेषम् अविष्ठाय हेमलम् असारकारिम् आनन्दाय स्त्रीशखम् प्रमुदे कुमारे पुत्रम् मेधाये रथकालम् धैर्याय तक्षाणम् श्रमाय कौलालम् मायायै कार्मारम् रूपाय मणिकारम् शुभे वपम् शरव्याय निषुकारम् ऐक्येधन्वकारम् कर्मणे ज्याकारम् दिष्टाय लज्जसर्गम् मृत्यवे मृगयम् अन्तकाय स्वनितम् संशये जालम् गेहाय पवतिम् निर्लज्जे परिविष्टम् आर्ते परिविधानम् अलाद्ये निजोपतिम् पवित्राय विरजम् प्रज्ञानाय नक्षत्रसदृशम् निष्कृत्ये वेदस्कारीम् पदाय पदाम् पर्णायामृतम् हरेभ्यः पौञ्जिष्टम् ऋक्षेणाभ्योनैतारम् पुरुषव्याघ्राय दुर्मदम् प्रियभ्यवन्मक्तम् गन्धर्वाप्सराभ्यो ग्राह्यम् सर्पदेवनेभ्यो प्रतिमलम् अरेभ्यः कितवम् व्यदाय अकितवम् शाचेभ्यो विदलकारम् यादुधानेभ्यः कण्डककारम् उत्सारेभ्यः कुब्जम् प्रमुदे वामनम् वाभ्यश्रावम् स्वप्नायान्धम् असन्माय पथिरम् संज्ञानाय स्मरकाले अकामाख्याय पदनम् आशिक्षाये प्रश्निनम् उपशिक्षाय अभिप्रश्निनम् मर्यादाये प्रश्न विभागम् तृतीयेष्टेन हृदयम् वैरहत्याय विशुनम् विरुध्ये क्षत्तारम् औपद्रष्टाय सङ्ग्रहेतारम् पदायाशरम् सोम्ने परिष्कन्दम् प्रियाय प्रियवादिनम् अयश्चाश्वसादम् मेधाय मासक्पल्पूने प्रकामाय रजयित्रीम् धायेदारुवाहारम् प्रधाय आग्नेन्धम् नागस्तवृक्षायाभिषेक्तारम् रथस्तविष्टवाय पात्रनिर्मेकम् देवलोकाय प्रेषितारम् मनुष्यलोकाय प्रकटितारम् सर्वेभ्यो लोकेभ्यो उपसेक्तारम् अवर्त्येवताय पमन्थिकारम् स्वर्गाय लोकाय भागदुःखम् परिशिष्टाय नागाय परिवेष्टारम् हर्मेभ्योऽस्तिपम् जवायाश्वम् पुष्टे गोपालम् तेजसे च बालम् वीर्याय विबालम् इलाये कीनाशम् कीलालाय दुराकालम् भद्राय ग्रहपम् श्रेयसे वित्तसम् अध्यक्षाय नक्षत्रारम् अन्यवे
अभ्योरन्याय तापकम् सदाभ्यो धैवरम् वेशन्ताभ्यो दाशम् उपस्थापनेभ्यो वैन्द्रम् नद्वनाभ्यः सौष्कलम् आर्याय वक्तम् अवार्याय मार्गारम् तीर्थेभ्य आनन्दम् विषमेभ्यो मीनालम् फलेभ्यः पर्णकम् गुहाभ्यः किरातम् स्थानभ्यो जम्बकम् पर्वतेभ्यः किम्पूर्णम् ऋतुष्वत्कायार्तनम् घोषाय भटम् अन्ताय बहुभागिनम् अनन्ताय मूकम् महदेवीनावादम् क्रोशाय पूर्णपद्मम् आक्रन्दाय दुन्दुभ्याघातम् अवरस्पराय शङ्खद्मम् विभुभ्यो जनसन्धायम् साध्येभ्यः सर्वम्नम् बीभत्सायै पौर्कसम् ओत्तेजागरणम् अभोद्येष्वपनम् सुलाये वानजम् कर्णाय हिरण्यकारम् विश्वेभ्यो देवेभ्यः सिद्मरम् पश्चाद्दोषाय ग्रावम् तृतीयेन वादिनम् यद्यावकल्पम् सकंसाय प्रसिद्धम् अताय मुद्गस्तनो बालभजे वीणावालङ्कनगङ्गीताय यावशेषाहुल्या धर्माय भद्रवरे कोणपद्मङ्गलामण्यम् पाणसङ्घातम् नृत्ताय मोदाय नकोशकम् आनन्दाय सलवम् अक्षराजाय कृतवम् कृताय स्वभाविनम् वेदाय आदिनपदशनम् द्वापराय महिस्वरम् कलये वास्थानम् दुष्कृताय जलकाचार्यम् अध्वरेण ब्रह्मचारिणम् शाजेभ्यः श्रीलकम् वासायी गोव्यच्छम् निरुध्ये गोघातम् शुधे गोविभक्तम् क्षुत्रुष्टाभ्यान्तम् योगाम् विचन्दन्तम् आकुंसम् भिक्षमाणपतिष्ठले गोम्ये पीठदर्पिणमालभजे अग्नयेकम् सदम् वायवे चाण्डालम् अन्तरिक्षाय वपुंसहत्तिनम् विवेकनदीम् सूर्याय यक्षम् चन्द्रमसे निर्मिणम् नक्षत्रेभ्यः किलासम् अन्ये शुक्लम् पिङ्गलम् रात्रे कृष्णम् पिङ्गाक्षम् वाचे पुरुषमालभजे प्राणपानम् यानमुदारम् तमानन्दानवायवे सूर्याय चक्षुरालभजे मनश्चन्द्रमसे दिग्भ्यश्रोत्रम् प्रजापतये पुरुषम् अतिरिलानरूपेभ्यालभजे अधिसमनिदीर्घम् अधिकृशमत्यकम् धलम् अधिशुक्लमधिकृष्णम् अधिसुलक्ष्ममधिलोमसम् अधि